नमस्ते सदा वत्सले मातृभूमे त्वया हिन्दुभूमे सुखं वर्धितो महामङ्गले पुण्यभूमे त्वदर्थे पदत्वेशकायो नमस्ते नमस्ते प्रभो शक्तिमन हिन्दुराष्ट्राङ्गभूता इमे सादरं त्वां नमामो वयम् त्वदीयाय कार्याय बद्धागतीयं शुभामाशिषं देहि तत्पूर्तये अजेयं च विश्वस्य देहि शक्तिं सुशीलं जगत्येन नम्रां भवेत् श्रुतं चेवयत्यन्तकाकीर्णमार्गं स्वयं स्वीकृतं नः सुगं कार्ये समुत्कर्षणं श्रेयसस्येकमुत्क्रं परं साधनं नाम वीरव्रतम् तदन्तः स्फुरत्वक्षयधेयनिष्ठ रदन्तः प्रजागर्तु तीव्रानिशम् विजेत्री जनः संहता कार्यशक्तिर्विधायास्य धर्मस्य संरक्षणम् परं वैभवं नेतुमेधा स्वराष्ट्र परं भवत्वा शिशाते वृषम्